भवत्याः नाम किं? मम नाम अनुष्का। भवत्याः पितुः नाम किं? मम पितुः नाम हनुमन्त। भवत्याः ग्रामस्य नाम किं? मम ग्रामस्य नाम नन्देश्वरी। भवती भाषणं करोति इति अहं श्रुतवान्। भाषणं करोति वा? तर्हि भाषणं करोतु मा, पश्यामः। अहं साम्प्रतं संस्कृतभाषायाः विषयादियुक्तुम् इच्छामि। संस्कृतभाषा कथम् अस्ति इत्युक्ते सुरससुबोधा विश्वमनोज्ञा ललितारुद्या रमणीया अमृतवाणी संस्कृतभाषा अमृतवाणी संस्कृतभाषा नैव कृष्णा न च कठिना नैव कृष्णा न च कठिना संस्कृतभाषा सुरनां भाषा विश्वापेक्षिता भाषा सुललिता हृदयङ्गना रमणीया एषा भाषा न 55 वर्षाणि सप्तमासे दिनत्रयं भोजराजेन काले सामान्यजना संस्कृत एव व्यवहरन्तः सन्मार्गे एकदा भोजराजः गच्छन् आसीत् तदा एकं काष्ठवाहकः हे राजन् काष्ठं न बाधते बाधति बाधते इति प्रति अवदत् तदर्थं संस्कृतभाषा एकवर्गशा भाषा नास्ति सर्वेषां भाषा अस्ति। धन्यवादः। संस्कृत भाषा वदतु वदतु लिखतु लिखतु राजा